कल्पद्रुमः कल्पितमेव सूते सा कामधुक् कामितमेव दोग्धि। चिंतामणिश्चिंतितमेव दत्ते सतां हि संगेः सकलं प्रसूते। सद्भिः सभाजिताः सुसंस्कृताः भाषा प्रेमिणः दर्शकाः वार्तावल्याः यात्राक्रमे प्रस्तूयमाने 1,500तमे अंके भवतां समेषामपि हृदा स्वागतं करोमि। एषः अहं गवीशद्विवेदी। प्रवाचनदायित्वं निभालयन्ती अहं लता वसिष्ठः अपि सादरम् अभिवादये वार्तावली सुहृदः प्रिय प्रेक्षकान्। दर्शकानां सहयोगेन वार्तावली कार्यक्रमः संस्कृत जगति किं वा शिक्षा जगति जातः प्रसिद्धः। सत्सु अपि अनेकासु बाधासु संस्कृतदीपरूपः एषः कार्यक्रमः दशभ्यः वर्षेभ्यः निरन्तरं संस्कृत जगत् प्रदीप्तं करोति। सत्यं ज्ञान विज्ञान भाषा संवलितः एषः कार्यक्रमः बालान् वृद्धान् अपि आकृष्टान् करोति, यतः कार्यक्रमे अभिनिविष्टाः भवन्ति विविध प्रभागाः। तेषु विविध प्रभागेषु आद्ये केन्द्रज प्रभागे तावत् प्रस्तूयते हिन्द्याङ्ग्लानुवाद सहितम् एतदङ्कीयं सुभाषितम्। मरुद्भिः पीड्यमानोऽपि संत्यक्तोऽपि दिवानिशम् विषयस्नेहरहितो रत्नदीपः प्रकाशते। हवा के झोंकों से पीड़ित होने पर, छोड़ दिए जाने पर एवं उपभोग पदार्थों रूपी तेल से रहित होने पर भी रत्न रूपी दीपक दिन रात प्रकाशित होता है। Even amidst fierce winds, in solitude and without the oil of sensory joy, the jewel-like lamp of inner light glows on, unwavering through day and night. शोभनं सुभाषितं रत्नदीपवत् अनारतं प्रकाशितः भवेत् आस्माकीनः एषः वार्तावली कार्यक्रमः। नूनमेव दर्शकाः, वार्तावल्यां साम्प्रतं क्रमः अस्ति देश विदेश गतस्य विविध क्षेत्रीय वार्ताक्रम प्रदर्शनस्य। एतदर्थमेव सत्संकल्पितं प्रवाहि वार्ताक्रमम् अवलोकयामः अत्र। प्रधानमंत्री नरेंद्र मोदी बिहार पश्चिम बंगाल राज्ययोः क्रमशः 200-700 कोटि रूप्यक मूल्यान्वितानाम् अथ 400-500 कोटि रूप्यक समन्वितानां विकास परियोजनानां लोकार्पणं शिलान्यासं च कृतवान्। प्रधानमन्त्रिणा बिहार राज्ये पश्चवर्ति वर्गीयाणाम् इतोपि विकासाय प्रशासन तत्परता उद्घुष्टा अथ पश्चिम बंगाल राज्ये भ्रष्टाचारापराध प्रकरणानां वर्धनाय ममता प्रशासनं भृशम् आक्षिप्तम्। जुलाई मासस्य 21 दिनाङ्कात् संसदः प्रावृट् सत्रं समारभते। तावत् प्रावृट् सत्रात् प्राक् प्रशासनेन सर्वदलीयं समुपवेशनं समाकारितमस्ति। अवधेयास्पदमेतत् यत् अष्टादश्याः लोकसभायाः एतत् पञ्चमं सत्रम् ऑगस्ट मासस्य 21 दिनाङ्कं यावत् समायोजितं स्यात्। राष्ट्रपति पदासीना द्रौपदी मुर्मु नवदिल्ली स्थिते विज्ञान भवने ऐषमः प्रतिष्ठितान् स्वच्छता सर्वेक्षण पुरस्कारान् प्रदत्तवती। एतत् स्वच्छता सर्वेक्षणं रिड्यूस रियूज रिसाइकल इत्याख्ये विषये केन्द्रितमासीत्। तावत् उत्कृष्ट स्वच्छता संवलितानां 10 लाख जनसंख्यायुतानां नगराणां श्रेणीक्रमे इन्दौर नगराय प्रथमः पुरस्कारः, सूरत नगराय द्वितीयः पुरस्कारः, नवी मुम्बईति स्थलाय तृतीयः अथ विजयवाड़ा इत्येतस्मै नगराय चतुर्थः पुरस्कारः प्रदत्तं गतः। राजस्थान राज्यस्य जयपुर नगरे वृत्ति सहकारोत्सव सम्मेलनस्य आयोजनम् अभवत्, यत्र केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः मुख्यातिथित्वं निभालयन् उक्तवान् यत् गतैकादश वर्षेषु मोदी प्रशासनेन देशे 60 कोट्यधिकेभ्यः निर्धनेभ्यः गृहाणि, शौचालयाः, वातेन्धन विद्युत् निःशुल्क खाद्यान्नादि सौविध्यानि च प्रदत्तानि इति। पहलगामातङ्क्याक्रमणस्य उत्तरदायी TRF इत्येतत् संयुक्त राज्य अमेरिकादेशेन आतङ्कि संघटनम् उद्घुष्टमस्ति। एतस्मै सम्पत्ति धन प्रापणादिकं सर्वं तावत् अवरुद्धम्। विदेशमन्त्री डॉक्टर एस जयशंकरः भारत संयुक्त राज्य अमेरिकादेशयोः मध्ये आतङ्कवादरोधी सहयोगम् उद्दिश्य दृढपदक्षेपम् एतं प्रतिपुष्टवान्। भारतीयान्तरिक्ष यात्री ग्रुप कैप्टन इत्यनेन पदेन भूषितः च शुभांशु शुक्लः पृथ्वीं प्रत्यागतवान्। एक्सियो मिशन 4 इत्येतस्य अभियानस्य अन्तर्गतम् 18 दिनानि यावत् असौ अन्ताराष्ट्रियान्तरिक्षस्थानके भूत्वा अन्येन अन्तरिक्षयात्रित्रयेण सह पृथ्वीं प्रत्यावर्तितवान्। टेनिस
क्रीडायाः प्रसिद्धायां विम्बल्डन् प्रतियोगितायां पुरुषैकल वर्गस्य निर्णायक चक्रे प्रथमवारं क्रीडता इटली देशस्य यानिक सिनर इत्येतेन विम्बल्डन् प्रतियोगितायां वारद्वयं विजेतृत्वं भजमानः स्पेन देशस्य कार्लोस अल्कराज पराजितः। अथ विम्बल्डन् पुरुषैकल वर्गीयां वैजयन्तीं सिनर इत्यसौ अर्जितवान्। शत्रुञ्जय क्रीडायाः प्रसिद्धः भारतीय क्रीडकः ग्रैंड मास्टर विरुद्धभूषितः रमेश बाबू प्रज्ञानन्दः लास वेगास इत्यत्र प्रतियोगिताक्रमिके विशिष्टे संघट्टे जगतः शीर्षस्थं क्रीडकं मैग्नस कार्लसन इत्येतं सप्रभुत्वं पराजित्य सर्वतः प्राशस्त्यम् अप्तवान्। प्रवाहि वार्ताक्रमस्य समनन्तरं पवित्रे पावने च श्रावणमासे वृत्तमस्ति आस्थादिभावभरितम्। श्रावणमासः एषः भगवतः शङ्करस्य मासः इति प्रकीर्त्यते। एतस्मिन् मासे शिवभक्ताः तीर्थाटनं कुर्वन्ति। अत्र क्रमे एव प्रसिद्धा अस्ति अमरनाथ यात्रा। किमस्ति अमरनाथ माहात्म्यं, किञ्च अस्ति यात्रायाः वैशिष्ट्यम्, आयान्तु अवलोकयामः एतेन वृत्तेन। नमः शशांक लेखांक जटाभार महेश्वर गंगा तरंग निर्धूत जटाभार नमोस्तुते। भगवान शंकरः महादेवः महेश्वरः। वस्तुतः महादेवं स्मरन्तः महेश्वरमेव भजन्तः तीर्थं प्रति प्रयान्ति सश्रद्धं सोत्साहं हि श्रद्धालवः। तीर्थानि सर्वदा यान्ति तीर्थानां कारणं हरिः तीर्थी कुर्वन्ति तीर्थानि सतां संसर्गतो गतिम्। श्रद्धास्था भाव भरिता यात्रा आध्यात्मिकी यात्रा नाम मानव जीवन लक्ष्य भूता भगवत प्राप्ति यात्रा ही भवति वस्तुतः तीर्थयात्रा। तीर्थयात्रासु विशिष्टा ही अस्ति प्राचीन कालतः तपस्विभिः संपूजिता हिमालयोत्तुंग शिखरेण सति प्रदेशेण ऋषि कश्यपस्य च कश्मीरेण संबद्धा हिमस्वरूपा अमरनाथ यात्रा। अमरनाथ यात्रायाः सविस्तरं माहात्म्य वर्णनं शास्त्रेषु अनेकत्र अस्ति बहुधा समुल्लिखितं। यत्र संप्राप्य तीर्थयात्रां च समाचर्य ऋषयः अपि बभूवुः धन्यधन्याः। अमरेशे नरः स्नात्वा गोशतस्य फलं लभेत् इत्यादिषु श्लोकेषु वस्तुतः हिमस्वरूपं महादेव दर्शनम् अमरेश्वर दर्शनम् अमरनाथ दर्शनं वा परम पुण्य फलप्रदं पापनाशकं च अस्ति सप्रमाणं समुपवर्णितम्। अनेक तीर्थ समाने हि तपसा पूजिते अमरनाथ तीर्थ यात्रावधौ श्रद्धया भक्ति भावनया हिमलिंगाकार दर्शनं समाचरन् सर्वथा शुद्धः शिवभक्तः साक्षात् मोक्षमधिगच्छति। वस्तुतः सर्वविध शांति सुख संतोषं च प्राप्नोति। तपस्विभिः तपसा तप्तायाः अमरनाथ तीर्थयात्रायाः वास्तविकम् उद्देश्यं तु अस्ति मनसा वाचा कर्मणा शुद्धिं समाचर्य शिवत्वं साक्षिभावत्वं च संधार्य समुचितः समाचारः इत्येव अस्ति। वस्तुतः तीर्थाचारः अध्यात्माचारः शिवाचारः अथ शिवोऽहम् इति विचारः। लता वसिष्ठः वार्तावली वृत्तम् डीडी न्यूज़। सनाथीकृताः वयम् अमरनाथाधृतेन वृत्तेन श्रद्धालूनाम् एषा तीर्थयात्रा निर्बाधं प्रवर्तेत इत्यस्ति नः कामना। सहैव अस्माकीना वार्तावली यात्रा अपि अनारतं संवर्धेत। एतदर्थं प्रस्तुतिक्रमे अग्रे अस्ति सुचिन्तितः संवादविशेषः। दर्शकाः जानन्ति भवन्तः यत् संस्कृतभाषा लक्षाधिकानां भारतीयानां मातृभाषा अस्ति।
न केवलं भारतीयाः एव प्रत्युत वैदेशिकाः अपि इमां देवभाषां वदन्तः मनसा भारतीयाः जायन्ते। एतादृशी एव संस्कृतभाषिणी मेक्सिको देशे लब्धजन्मा परं केनडा वास्तव्या अस्ति त्रिज्या प्रभागे अतिथिरूपा। विश्व संस्कृत सम्मेलनावसरे अस्मत् सहयोगिना डॉक्टर नारायण दत्त मिश्रेण एतया सह साधितं संवादम् अवलोकयामः अत्र। मेक्सिको देश वास्तव्या अथ साम्प्रतं केनडा देशे संस्कृताय नाम कार्यं कुर्वती काचन विशिष्टा महिला अस्मत् समक्षं विश्वसंस्कृतसम्मेलनस्थले राजते। तस्याः नाम संस्कृतं नाम वाणी इति अस्ति। तावत् तया सह एव संवादं साधयामः। नमो नमः महोदय। नमो नमः महोदय। भवत्याः परिचये तु मया उक्तं यत् भवत्याः नाम वाणी इति, परन्तु इतोपि स्वविषये। अहम् इदानीं कनादेशे वसामि। मम जन्मभूमिः मेक्सिको, मम धर्मभूमि केनडा, परन्तु मम हृदयक्षेत्रे भारतम्। बहु सम्यक्। तर्हि अत्र विश्वसंस्कृतसम्मेलनस्थले काठमाण्डुनगरे अत्र भवती उपस्थिता। तत्र शोधपत्रस्य वाचनं कृतवती अथवा किम् अत्र कः विशेषः अनुभवः भवत्याः? अत्र आगत्य महान् सन्तोषम् अनुभवति। अत्र बहवः बहूनि मित्राणि मिलितवती, भारततः विदेशितः सर्वत्र विश्वात् बहवः जनाः आगतवन्तः। तर्हि तैः सह संस्कृतेन सम्भाषणं कृतवती। अनन्तरं न केवलं संस्कृतपण्डिताः, न केवलम् अध्यापकाः, अपि च संस्कृतप्रेमिकाः अत्र उपस्थिताः। अहं कन्नडदेशे तत्र संस्कृतकार्यं करोमि। संस्कृत भरत्याः कार्यकर्त्री अस्मि। तत्र अहम् इतोपि पठामि, किञ्चित् पाठयामि, किञ्चित् प्रथमस्तरः केवलं। मम नाम किं करोति सः एवं प्रथमः स्तरः सरलम्। तत्र नाम के पठन्ति? नाम छात्राः नाम लघुबालकाः वा, विद्यालयीयाः वा, महाविद्यालयीयाः, विश्वविद्यालयीयाः वा, अथवा साधारणः जनाः? प्रौढाः जनाः। प्रौढाः जनाः। नाम ये सेवानिवृत्ताः जाताः तथाविधाः वा? ते तत्र निवसन्ति। नॉर्थ अमेरिका, कनाडा देशे अथवा अमेरिकादेशे तत्र निवसन्ति, कार्यं कुर्वन्ति, अनन्तरं गृहम् आगत्य संस्कृतं पठन्ति। भवत्या तु एतस्मिन् विश्वसंस्कृतसम्मेलने शोधपत्रमपि पठितम्। इदानीं ततः नाम सा प्रक्रिया कथं? नाम इदानीं संस्कृतं यः न जानाति स्म सा जानाति, इदानीं ज्ञात्वा शोधपत्रमपि लिखति। कथं क्रमः जातः? का कथा एतस्य? बहूनि वर्षाणि प्रयत्नं कृतवती वक्तुम्। अतः वयं पठितुं शक्नुमः किल, एतत् अवगच्छामः किम् अस्ति, किञ्चित् अनुवादं कर्तुं शक्नुमः, परन्तु संस्कृतं मुखात् निसरेत् किञ्चित् अन्यविशेषः अस्ति किल, वक्तव्यं। संस्कृतसम्भाषणं किञ्चित् मम कृते किञ्चित् आरम्भे किञ्चित् क्लेशः आसीत्, अतः मम मातृभाषा स्पानिश् अस्ति, तर्हि सम्बन्धः किञ्चित् अस्ति, परन्तु अधिकं न। मम पदज्ञानम् इतोपि आवश्यकं, किञ्चित् इतोपि विभक्तिविषये, कर्मणि प्रयोग इत्यादयः किञ्चित् करोमि। तर्हि एतस्मिन् वर्षे अहं चिन्तितवती किञ्चित् करिष्यामि। तर्हि अस्माकं गणः भारतीयाः गणः कन्नडदेशे एकं प्रोजेक्ट् अस्ति, तत्र एकं प्रयोजनकार्यम् अस्ति। तत्र एकं चलनचित्रं कृतं। तत् कृत्वा वयं चिन्तितवन्तः एतत् दर्शयामः। किमर्थम् इत्युक्ते एतत् चलनचित्रं पुराण अस्ति, तत्र पुराणेषु अस्ति एतत् श्रीसत्यनारायणकथा। तर्हि तत्र पुराणे अस्ति एतत्। तर्हि एतस्मिन् विषये मम
प्रेसेण्टेशन् जातम्। अत्र नाम शोधपत्र प्रस्तुतिक्रमे एतस्य विषयस्य प्रस्तुतिः आसीत् अत्र? आम्, अत्र आसीत्। अत्र अहं किञ्चित् उक्तवती किमर्थम् एतत् चलनचित्रं के कृतवन्तः, जनाः चलनचित्रं दृष्ट्वा कः अनुभवः, किं चिन्तनं, किमर्थम् एतत् चलनचित्रम्। यतोहि भारते तु सत्यनारायणकथादीनां केवलं श्रवणं भवति, परन्तु कथं विचारः आगतः भवत्याः मनसि यत् वस्तुतः एतस्मिन् विषये चलनचित्रं नाम वीडियो स्यात् इति? किमपि विशिष्य नाम चिन्तितवती वा यत् चलनचित्रम् एतदर्थं स्यात्? न, अहं पूर्वं न चिन्तितवती। एतत् चलनचित्रं 2010 इति चिन्तनम् आसीत् कानडादेशे। एकः कुटुम्बः कानडादेशे प्रतिवर्षे गुरुपूर्णिमा अस्ति, तर्हि तस्मिन् समये पूजां कृत्वा कथा भवति, कथा पठन्ति। अनन्तरम् अग्रे किञ्चित् जनाः बहवः आगच्छन्ति। अनन्तरं 2017 इति तत्र US मध्ये गोष्ठीमेलने, संस्कृतभारत्याः गोष्ठीमेलने तत्र कार्यकर्तारः ते सम्भाषणं कृत्वा चिन्तितवन्तः किमर्थम् एतत् दर्शनाय अथ एतस्य पृष्ठे नाम किं कारणम् अधिकजनाः जानीयुः एतस्मिन् विषये एतदर्थम्। आम् तत् मुख्यः विषयः अतः भारतीयजनाः अमेरिकादेशे निवसन्ति, कनाडादेशे निवसन्ति अथवा भारतात् बहिः, तर्हि एतस्मिन् ज्ञानं दर्शयितुं शक्नुमः। बहु शान्त्या नाम समीचीनरीत्या वदति। के सहयोगिनः जाताः एतस्यां यात्रायां? नाम संस्कृतं यदा प्रभृति ज्ञातवती भवति तदा अन्ये नाम केचन अन्येपि नाम प्राप्ताः भवेयुः, यं दृष्ट्वा यतः शिक्षां प्राप्य यतः प्रेरणाम् अवाप्य अधिकं किमपि अवाप्तवती स्यात् संस्कृतविषये भवति। प्रेरकाः जनाः सन्ति, परन्तु अहम् अन्तरङ्गे मम मनसि अहं परम्परा स्वयमेव चिन्तितवती। मम जिज्ञासा स्वयमेव प्राप्तवती। मम संस्कृतस्य रुचिः तर्हि भारते बहवः भाषाः सन्ति, तर्हि ताः भाषाः श्रुत्वा संस्कृतशब्दान् अपि श्रुतवती। तत् श्रुत्वा अहं संस्कृतं पठनीयं, यदि अहं सनातनधर्मविषये अवगन्तुम् इच्छामि, संस्कृतं ज्ञातव्यं। एतत् मम चिन्तनं। मम एतत् केचन मित्राणि वदन्ति न संस्कृतं न आवश्यकं, परन्तु अहं चिन्तयामि संस्कृतम् आवश्यकं, न केवलं पठनं परन्तु अपि सम्भाषणम्। अतः इदानीम् अहं सम्भाषणस्तरे अस्मि, परन्तु किञ्चित् मन्दम् अग्रे गच्छामि एतत् ज्ञानं प्राप्य। संस्कृतभारती बहवः स्तराः सन्ति अपि। प्रथमं सम्भाषणं कृत्वा इदानीं किञ्चित् एतत् संस्कृतसम्भाषणम् एकं द्वारम् अस्ति। अस्तु महोदय, मम अन्तिमः प्रश्नः यत् संस्कृतभारत्या नाम सम्बद्धा भवति, सम्प्रतं केनडादेशे कार्यं करोति, तत्र किं कार्यं करोति, अथवा केनडादेशे अथवा भवदीये मेक्सिको देशे संस्कृतस्य स्थितिः कीदृशी अस्ति? विश्वविद्यालयाः सन्ति, वैंकूवर् अस्ति, तत्र संस्कृत डिपार्ट्मेण्ट् अस्ति, अपि च मोन्ट्रेल् नगरे मकील् विश्वविद्यालयः अस्ति, तत्रापि संस्कृतं वर्तते। संस्कृतभारती तत्र कथं कार्यं करोति? तत्र अहं फुल् टैम् कार्यं करोमि, तर्हि तत् कृत्वा गृहम् आगत्य तत्र मम पठनं चलति, तत्र सर्वम् अन्तर्जाले, अपि च कदाचित् मेलनानि सन्ति, तर्हि अभ्यासः। अनन्तरम् अन्तर्जाले मध्ये सेण्ट्रल् संस्कृतं यूनिवर्सिटि अस्ति, तत्र अपि किञ्चित् आरम्भं करिष्यामि।
अस्तु बहुशः धन्यवादाः तर्हि ईदृशीं संस्कृतवाचं नाम श्रुत्वा मन्ये अस्मदीयाः येऽपि दर्शकाः ते नाम अवश्यमेव प्रेरिताः भवेयुः एतदेव तावत् अहं सर्वेभ्यः विज्ञापयन् अत्र भवत्यै धन्यवादं समर्पयामि नमो नमः संस्कृत भाषा समन्वितः एषः संवादः शोभनः संवृत्तः दर्शकाः कार्यक्रमे सम्प्रति कालः आगतः संस्कृत गीत संगीत श्रवणस्य यतः श्रावण मासः अस्ति प्रवर्तमानः तस्मात् महादेव वन्दनम् एव भवतु अत्र संस्कृत संगीत निर्जरी क्रमे भवताम् आस्वादनाय। भस्माङ्गरागाय महेश्वराय नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय नमः शिवाय ॐ नमः शिवाय। शन्तनोतु शङ्करः भगवदाराधनं स्तोत्र मंत्रादीनां च श्रवणं मनः शान्तं करोति आत्मतृप्तिः भवति वस्तुतः। सत्यं वदति भवान् इतोपि संतृप्तिः वार्तावल्याः दर्शकानां प्रतिक्रियाभिः अपि भवति। 1,500तमम् अङ्कं यावत् वार्तावल्याः एषा यात्रा दर्शकानां सहयोगेन शुभकामनाभिः एव पूर्णतां जायमाना। अधो लिखितेषु सम्पर्कसूत्रादिषु प्राप्तासु एतादृशानामेव दर्शकानां प्रतिक्रियासु काश्चन अत्र प्रदर्श्यन्ते। वार्तावलीं पश्यामि शुभकामना। अहं प्रतिसप्ताहं सपरिवारं संस्कृतवार्तावलीं पश्यामि शृणोमि च तत् बहु सम्यक् अस्ति। मम परिवारेण सह वार्तावलीं पश्यामि तेन मम भाषा विकासः जातः। भवन्तः अपि पश्यन्तु बहु सम्यक् अस्ति। संस्कृत सिर्फ एक भाषा नहीं बल्कि एक जीवन दर्शन है और मेरी ये गहरी कामना है कि वार्तावली जैसे कार्यक्रम हमेशा इसी तरह हम सबको ज्ञान अच्छी सोच और अपनी संस्कृति के गौरव से जोड़ते रहे। हर संस्कृत अनुरागी के लिए ये प्रोग्राम बहुत ही खास है। नौजवानों में संस्कृत के प्रसार के लिए ये प्रोग्राम बहुत ही अहम भूमिका निभा रहा है। ऐसे ही वार्तावली शो आगे चलता रहे। संस्कृत भाषायाः भारतीय सांस्कृतिक परंपरायाः संरक्षणे तद्गौरवज्ञापने व्यापृता अस्ति संस्कृत साप्ताहिकी पत्रिका वार्तावली। इयं वार्तावली संस्कृत पत्रिका उत्तरोत्तरं प्रकर्षं प्राप्नुयात्। पंचशत्यास्तु संकल्पः 10 वर्षेष्वजायत दर्शम दर्शम समुत्कर्षम अत्यन्तं मोमुदीम्यहम्। प्रतिक्रियाः प्रेषणार्थं धन्यवादाः भवद्भ्यः सर्वेभ्यः। समयाभावात् सर्वानपि प्रतिक्रिया सन्देशान् अत्र प्रदर्शयितुं न शक्नुमः तस्मात् क्षन्तव्याः वयम्। अनुज्ञापनीयाः च सम्प्रति नूतनाङ्क सज्जतायै तावत् श्रावण मासे शिवम् आराधयन्तः संस्कृत कार्यक्रमेषु अनुरक्ताः भवन्तु सेवादिकार्येषु सततं योगदानं कुर्वन्तु। नमो नमः। यक्षस्वरूपाय जटाधराय विनाथहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय दिव्याय
शिवाय